अथ कृष्णयजुर्वेदीय विश्वकर्म सूक्तम्। श्री गुरुभ्यो नमः। हरिः ओम्। य इमा विश्वा भुवनानि जुह्वदृशिर्होतानि शसादापितानः स आशिषा द्रविणमिच्छमानः परमच्छदो वर आविवेश विश्वकर्मा मनसा यद्विहाय धाता विधाता परमोत सन्द्रक तेषामिष्टानि समिषा वदन्ति यत्र सप्तर्षीन् पर एकमाहुः यो नः पिता जनिता यो विधाता यो नः सतो अभ्यासज्रजान यो देवानां नामधा एक एव तगुंसं प्रश्नं भुवनायन्त्यन्या तायजन्त द्रविणगुंसमस्मारुषयः पूर्वे जरितारो न भूना असोर्ता रजसो विमाने ये भूतानि समकृण्वन् विमानि न तं विदाथय इदं जजानान्यद्युष्माकमन्तरं भवादि निहारेण प्रावृता जल्या च सुदृपमुग्धशासश्चरन्ति परो दिवा परयेन पृथिव्या परो देवेभिरसुरैर्गुहायत खड्गस्विद्गर्भं प्रथमं दध्रापो यत्र देवाः समगच्छन्त विश्वे तमिद्गर्भं प्रथमं दध्रापो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभावद्येकमर्पितं यस्मिन्निदं विश्वं भुवनमधिश्रितम् विश्वकर्मा यजनिष्ठदेव आदिर्गन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौषधीनामपां गर्भं व्यदधात् पुरुत्रा चक्षुषः पिता मनसा हि धीरो धृतमेने अजनन्नन्दमाने यदेदन्ताददृगम् अन्तपूर्व आदित्या वा पृथिवी अप्रथेताम् विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तभुत विश्वतस्तात् सम्बाहुभ्यां नमति सम्पदत्रैर्या वा पृथिवी जनयन् देव एकः किग्गस्विदासीदधिष्ठानमारम्भणं कथमत्सित् किमासीत् यदि भूमिं जनयन् विश्वकर्मा विद्यामौर्णोन्महिना विश्वजक्षाः किग्गस्विद्वनं कबुसवृक्ष आसीत् यतोऽद्या वा पृथिवीनिष्ठदक्षुः मनीषिणो मनसा पृच्छते दुदद्यदध्यतिष्ठद्भुवनानि धारयन् या ते धामानि परमानि या भमाया मध्यमा विश्वकर्मन्नुदेमा शिक्षा सखिभ्यो हविषस्वधाव स्वयं यजस्वधनुवं जुषाणः वाचस्पतिं विश्वकर्माणमूदये मनोयुजं वाजे हद्याहुवेम स नो नेदिष्ठा हवनानि जोषते विश्वशम्भोरवसे साधुकर्मा विश्वकर्मन् हविषा वा वृथा न स्वयं यजस्वधनुवं जुषाणः मुह्यं वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु विश्वकर्मन् हविषा वर्धनेन त्रातारमिन्द्रमकृणोरवद्यम् तस्मै विषस्समनमन्तपूर्वीरयमुग्रो विहव्यो यथा सत् समुद्राय वयुनाय सिन्धूनां पतये नमः नदीनागुं सर्वासां विद्ये जुहुता विश्वकर्मणे विश्वाहामर्त्यगुं हविः।